श्रीगुरुभ्यो नमः। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म தஸ்மை ஸ்ரீ குரவே நமஹ. முதல் அத்தியாயம் 26வது ஸ்லோகம். ராஜோவாச்ச. राजोवाच राजोवाच। यैर्निरस्तो भवान् लुब्धैः। यैर्निरस्तो भवान् लुब्धैः। यैर्निरस्तो भवान् लुब्धैः। पुत्रदारादिभिर्धनैः। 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 यैर्निरस्तो भवान् लुब्धैः। यैर्निरस्तो भवान् लुब्धैः। यैर्निरस्तो भवान् लुब्धैः। पुत्रदारादिभिर्धनैः। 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 यैर्निरस्तो भवान् लुब्धैः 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 पुत्रदारादिभिर्धनैः। तेषु किं भवतः स्नेहम्। तेषु किं भवतः स्नेहम्। तेषु किं भवतः स्नेहम्। अनुबध्नाति मानसम्। अनुबध्नाति मानसम्। अनुबध्नाति मानसम्। तेषु किं भवतः स्नेहम्। तेषु किं भवतः स्नेहम्। तेषु किं भवतः स्नेहम्। अनुबध्नाति मानसम्। अनुबध्नाति मानसम्। अनुपद्नाति मानसम्। अनुपद्नाति मानसम्। तेषु किं भवतः स्नेहम् अनुबध्नाति मानसम्। तेषु किं भवतः स्नेहम् अनुबध्नाति मानसम्। तेषु किं भवतः स्नेहमनुबध्नाति मानसम्। तेषु किं भवतः स्नेहमनुबध्नाति मानसम्। तेषु किं भवतः स्नेहमनुबध्नाति मानसम्। वैश्य उवाच। वैश्य उवाच। वैश्य उवाच। एवमेतद्यथा प्राह। एवमेतद्यदा प्राह। एवमेतद्यदा प्राह। भवानस्मद्गतं वचः। भवानस्मद्गतं वचः। भवानस्मद्गतं वचः। किं करोमि न बध्नाति। किं करोमि न बध्नाति। किं करोमि न बध्नाति। मम निष्ठुरतां मनः। मम निष्ठुरतां मनः। मम निष्ठुरतां मनः। एवमेतद्यथा प्राह। एवमेतद्यदा प्राह। एवमेतद्यदा प्राह। भवानस्मद्गतं वचः। भवानस्मद्गतं वचः। भवानस्मद्गतं वचः। किं करोमि न बध्नाति। किं करोमि न बध्नाति। किं करोमि न बध्नाति। मम निष्ठुरतां मनः। मम निष्ठुरतां मनः। मम निष्ठुरतां मनः। एवमेतद्यथा प्राह भवानस्मद्गतं वचः। एवमेतत् यथा प्राह भवानस्मत् गतं वचः। एवमेतत् यदा प्राह भवानस्मत् गतं वचः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। एवमेतद्यथा प्राह भवानस्मद्गतं वचः। एवमेतत् यदा प्राह भवानस्मद्गतं वचः। एवमेतत् यदा प्राह भवानस्मद्गतं वचः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। एवमेतद्यथा प्राह भवानस्मद्गतं वचः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। एवमेतत् यदा प्राह भवानस्मद्गतं वचः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। एवमेतत् यदा प्राह भवानस्मद्गतं वचः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। यैः सन्त्यज्य पितृस्नेहं। यैः सन्त्यज्य पितृस्नेहं। यैः सन्त्यज्य पितृस्नेहं। धनलुब्धैर्निराकृतः। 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 पतिस्वजनहार्दं च। पतिस्वजनहार्दं च। पतिस्वजनहार्दं च। हार्दितेष्वेव मे मनः। ஆர்திதேஷ்வே मनः। சொல்றேன், நான் சொல்லிடுறது. ஹார்திதேஷ்வேவ மே மனः। ஆர்திதேஷ்வேவ மே मनः। ஆர்திதேஷ்வேவ மே मनः। यैः सन्त्यज्य पितृस्नेहं। यैः सन्त्यज्य पितृस्नेहं। यैः सन्त्यज्य पितृस्नेहं। धनलुब्धैर्निराकृतः। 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 पतिस्वजनहार्दं च। पतिस्वजनहार्दं च। पतिस्वजनहार्दं च। हार्दितेष्वेव मे मनः। हार्दितेष्वेव मे मनः। हार्दितेष्वेव मे मनः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। पतिस्वजनहार्दं च। हार्दितेष्वेव मे मनः। पतिस्वजनहार्दं च आर्तितेष्वेव मे मनः। पतिस्वजनहार्दं च आर्तितेष्वेव मे मनः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः। पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः। पतिस्वजनहार्दं च आर्तितेष्वेव मे मनः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। पतिस्वजनहार्दं च आर्तितेष्वेव मे मनः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। पतिस्वजनहार्दं च आर्तितेष्वेव मे मनः। किमेतन्नाभिजानामि। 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 जानन्नपि महामते। जानन्नपि महामते। जानन्नपि महामते। यत्प्रेम प्रवणं चित्तं। यत्प्रेम प्रवणं चित्तं। यत्प्रेम प्रवणं चित्तं। विगुणेष्वपि बन्धुषु। विगुणेष्वपि बन्धुषु। விகுணேஷ்வபி பந்துஷு. இந்த பாவை அழுத்த வேண்டாம். விகுணேஷ்வபி பந்துஷு. விகுணேஷ்வபி பந்துஷு. விகுணேஷ்வபி பந்துஷு. கிமேதன்னாபிஜானாமி. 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 जानन्नपि महामते। जानन्नपि महामते। जानन्नपि महामते। यत्प्रेम प्रवणं चित्तं। यत्प्रेम प्रवणं चित्तं। यत्प्रेम प्रवणं चित्तं। विगुणेष्वपि बन्धुषु। विगुणेष्वपि बन्धुषु। विगुणेष्वपि बन्धुषु। किमेतन्नाभिजानामि जानन्नपि महामते। किमेतन्नाभिजानामि जानन्नपि महामते। किमेतन्नाभिजानामि जानन्नपि महामते। यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु। यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु। यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु। किमेतन्नाभिजानामि जानन्नपि महामते। किमेतन्नाभिजानामि जानन्नपि महामते। किमेतन्नाभिजानामि जानन्नपि महामते। यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु। यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु। यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु। किमेतन्नाभिजानामि जानन्नपि महामते। यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु। किमेतन्नाभिजानामि जानन्नपि महामते। यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु। किमेतन्नाभिजानामि जानन्नपि महामते। यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु। तेषां कृते मे निःश्वासः। तेषां कृते मे निःश्वासः। तेषां कृते मे निःश्वासः। दौर्मनस्यं च जायते। दौर्मनस्यं च जायते। दौर्मनस्यं च जायते। तेषां कृते मे निःश्वासः। तेषां कृते मे निःश्वासः। तेषां कृते मे निःश्वासः। दौर्मनस्यं च जायते। दौर्मनस्यं च जायते। दौर्मनस्यं च जायते। तेषां कृते मे निःश्वासो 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 दौर्मनस्यं च जायते। करोमि किं यन्न मनः। करोमि किं यन्न मनः। करोमि किं यन्न मनः। तेष्वप्रीतिषु निष्ठुरम्। तेष्वप्रीतिषु निष्ठुरम्। तेष्वप्रीतिषु निष्ठुरम्। करोमि किं यन्न मनः। करोमि किं यन्न मनः। करोमि किं यन्न मनः। तेष्वप्रीतिषु निष्ठुरम्। तेष्वप्रीतिषु निष्ठुरम्। तेष्वप्रीतिषु निष्ठुरम्। करोमि किं यन्न मनस्तेष्वप्रीतिषु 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 निष्ठुरम्। मार्कण्डेय उवाच। मार्कण्डेय उवाच। மார்க்கண்டேய உவாச. இந்த ஸ்லோகங்களை நான் வரிசையா சொல்லிடுறேன். ராஜோவாச்ச யைர்நிரஸ்தோ பவான் லுப்தைஹ புத்திரதாராதிபிர்தனைஹ தேஷு கிம் பவத ஸ்நேஹம் अनुबध्नाति मानसम्। वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासः दौर्मनस्यं च जायते करोमि किं यन्न मनः तेष्वप्रीतिषु निष्ठुरम्। मार्कण्डेय उवाच वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।